ह्रींकारिमध्यङ्गायै नमः ओम ह्रीं ह्रींकारान्नकौस्तुभायै नमः ओम ह्रीं ह्रींकारमन्त्रसर्वस्वायै नमः ओम ह्रीं ह्रींकारपरसौख्यदायै नमः ओम ह्रीं श्री राजराजेश्वर्यै नमः ओम ह्रीं महागौरी त्रिपुरसुन्दर्यै नमः ओम ह्रीं ईशानमूर्ताय उमायै नमः ओम ह्रीं तत्प्रजवक्त्राय गौर्यै नमः ओम ह्रीं अघोरहृदयाय गंगायै नमः ओम ह्रीं वामदेवगुह्याय गणाम्बिकायै नमः ओम ह्रीं सद्योजातमूर्ति अंबिकायै नमः ओम ह्रीं हृदयाय वामिन्यै नमः ओम ह्रीं हृदयनिलिन्यै नमः ओम ह्रीं शिखायलकृण्यै नमः ओम ह्रीं कवचाय गर्भाङ्गिन्यै नमः ओम ह्रीं नेत्रेभ्यो पादहस्तायै नमः ओम ह्रः अत्राय गाम्बिन्यै नमः ओम ह्रीं भवस्य देवस्य पत्न्यै नमः ओम ह्रीं सर्वस्य देवस्य पत्न्यै नमः ओम ह्रीं ईशानस्य देवस्य पत्न्यै नमः ओम ह्रीं पशुपति देवस्य पत्न्यै नमः ओम ह्रीं रुद्रस्य देवस्य पत्न्यै नमः ओम ह्रीं उग्रस्य देवस्य पत्न्यै नमः ओम ह्रीं भीमस्य देवस्य पत्न्यै नमः ओम ह्रीं महते देवस्य पत्न्यै नमः ओम ह्रीं महादेवस्य पत्न्यै नमः ओम महागौरी त्रिपुरसुन्दरी देव्यै नमो नमः मम सर्वविद्यास्वरूपिणी मम सकल मनोरथभीष्टसिद्ध्यर्थ देवी जगन्माता सर्वमंगलस्वरूपिणी श्री विद्या परदेवता श्री राजराजेश्वरी ललिता त्रिपुरसुन्दरी देवता स्वरूपिणी श्री सौभाग्यलक्ष्मी माता त्रिपुरसुन्दरी महागौरी त्रिपुरसुन्दरी देव्यै नमो नमः संतोष्य सान्निध्य अनुग्रहार्थ फलसिद्धि त्रिपुरसुन्दरी प्रीत्यर्थे श्री ललिता सरस्वती महामन्त्रेण च कुङ्कुमार्चन पूजां समर्पयामि ओम जातवेदसे नमः यतो निदहाति वेदः सन परिणत चतुर्धानि विश्वानावेव सन्ति